सर्वजगन्नाथ नमस्कारं చేసుకుంటాను హస్తయోః దేవాః భద్రం పశ్యేమాక్షవర్యజత్రవరిగో సర్వభూతాన స్వామి ఓవఃపహే శ్రియో ఇమే అలంకరణార్థౌ क्षदान् समर्पयामि अदाय नमः ओं लंबोदराय नमः ओं विकटाय नमः ओं विघ्नराजाय नमः ओं गणाय नमः ओं भालचंद्राय नमः ओं गजाननाय नमः ओं वक्रतुंडाय नमः ओं शूर्पकर्णाय नमः ओं हिरंभाय नमः दाय नमः श्रीमन्महागणाय ओं निधनपतये नमः ओं निधनपदान्तिकाय नमः ओं ऊर्ध्वाय नमः ऊर्ध्वलिंगाय नमः हिरण्याय नमः हिरण्यलिंगाय नमः सुवर्णाय देवाय नमः सर्वाय देवाय नमः ईशानाय देवाय नमः पशुपते देवाय नमः उग्राय देवाय नमः स्थापित प्रत्यक्ष दीपौ दर्शयामि धूपादीपाय महनीय गुणात्मने चक्रवर्ती जय बोलो गजानन महाराज की।